श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री वेदपुरुषाय नमः। अथ खडन्यासः। हरिः ॐ मा मनो ज्योतिर्जुखतां माजस्य बृहस्पतिर्जज्ञमिमन्तानो त्वरिष्टं जन्यगुं तमिमन्दधातु विश्वे देवास इह मादयन्तामो प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अबोधग्निः समिधा जनानां प्रतिधेनुमिव यतिमुखातं मा जौवा इव प्रवया मुज्जिहानाः प्रवानवः शिश्रतेनाकामच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं प्रीतिभ्य वैश्वानरमृत आजातमग्निं कविगुं सम्राज्यमतिथिं जनाना मासन्ना पात्रं जनयन्त देवेः। ॐ शिखायैव खट्। ॐ मर्माणि ते वर्मणाच्छादयामि सोमत्वा राजा मृतेनानुवस्ताम् उरोर्भरीयोर्वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु। ॐ कवचाय हुं। ॐ विश्वतश्च चुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात चम्बाहुभ्यां धमति तं पततैर्द्या वा भूमि जनयन् देव एकः। ॐ नेत्रत्राय वौखट्। ॐ मानस्तोकेतन इमान आयुखिमानो गोकुमानो अश्वकुरीरिखः मानो वीरानुद्रवामिनो वधीरिहविक्मन्तः सदमित्वा हवामहे। ओमस्त्राय फट। अथ ध्यानम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तु तममरगणैर्व्याघ्रकीर्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। पापोऽहं पापकर्माहं पापात्मा पापसम्भवा पाहि मां सर्वदा देव सर्वपापहरो भव। ॐ श्री गणेशाय नमः। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो मम आहमजानि गर्वधमा त्वमजा श्रीगर्वधं गायत्री त्रिष्टुजगत्यनुष्टुपङ्क्त्या सह बृहतिस्नेहा ककुपशोचिभिः संयन्तु त्वा द्विपदा चतुःपदा त्रिपदा च कटपदाः विच्छन्दा जाचन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदेव्याः पूर्वे खां पन्थामनुदृश्य धीरा अन्वालेभिरेरत्यो नरस्मिन् जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिकाञ्ज्योतिरेक तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपचो मणिकिनो किणवन्ति विदते कुधीराः जदपूर्वं जत्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु तस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृते न सर्वं मा येन जज्ञस्तायते तप्तहोत तन्मे मनः शिवसङ्कल्पमस्तु। तस्मिन्निचः सामजजुगुङ्किरस्मिन् प्रतिष्ठिता रथनाभाभिवाराः तस्म्योचित्तं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। शिवसङ्कल्पमस्तु सुखारतिरस्वा निवजन्मनुज्ञाने नीयते विषुभिर्वा जिन इव हृत्पतिष्ठन् जदजिरञ्जविष्टन् तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपातत भूमिगुं सर्वचकृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं मा उतामृतस्वस्तेतानो जदन्येन तिरोहति एतावानस्य महिमा तु जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदेत् पुरुषः पादोऽस्येह भवत् पुनः ततोऽपि क्वं विक्रामत्साचनानतने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः तस्माद्यज्ञात् सर्वहुतः संभृतं बृहदाज्यं पशुस्ताश्चक्रे वायव्यानारण्याग्राम्यास्सजे तस्माद्यज्ञात् सर्वहुतरितः सामानि जनिरे छन्दागुंसि जनिरे तस्माद्यदु तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावो हजग्निरे तस्मात् तस्माज्जाता अजावय तं जन्यं वरेः किप्रौचन्पुरुकञ्जातमग्रतः येन देवा अयजन्त साध्यारिकयसजे यत्पुरुकं व्यदधुः कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरुपादा उचेते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य तद्वैश्य पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जात तस्योः सूर्यो अजायत सूत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसीर्णोद्योः समवर्तत पद्भ्यां भूमिर्दिशः सूत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविका देवाजन्यमतन्वत वसन्तोऽस्यासीदाज्यङ्क्रीक्म इद्मः तरद्धभिः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाजन्यतन्वाना अवन्यन् पुरुषं पशुं धनेन धन्यमयजन्त देवास्तानि धर्माणि प्रथमान्य सन्नातेहनाकं महिमानः सचन्द्रतत्र पूर्वे साध्याः सन्ति देवाः अधिभ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाज नमग्रे भेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वा मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिभजन्ति धीरा तस्मिन् हततुर्भुवन निविश्वास्यो देवेभ्य आतपति जो देवान् पुरोहितः पूर्वोज्यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मण जनयन्तो देवा अग्रे तदब्रुवन् विश्वैवं ब्राह्मणो विद्यादस्य देवा असन्वसे श्रीशते लक्ष्मी च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याक्तं इणन्निकाणामम्म इकाण सर्वलोकम् इकाण। हरिः ॐ।